वन्दे वन्दारु मन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति मृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसन्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमेक्षणार्धम् इन्दीवरोदर सहोदर मिन्दिरायाः अमीलिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनीकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुताळि ललितोरसि कैटभारे धाराधरे स्फुरति या तटिदङ्गनेवा मातः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाधिनि मन्मथेन मय्यापते तदिह मन्धरमेक्षणार्थं मन्दालसञ्च मकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्ग शिशौ विषण्णे दुष्कर्म धर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनान्भुवाः इष्टाविशिष्टमतयोऽपि नरा यया दयार्धा दृष्टास्ति विष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वज सुन्दरीति सेकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु शतपत्र निकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सेङ्गायुध वल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै
नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ति कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवाधिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारी हृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतरासुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणी ममृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवी मध्यलसः सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टां पदान्भोरुह पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासनपाणिना ललाटे लिखिता मक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्घ्रिणा ते धनिकद्वारनिवास दुःखदोग्रीम् अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिः रमाभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः कनकधारास्तवं यश्शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठे नित्यं स कुबेर समो भवेत्।